महाकुंभायोजनात् पूर्वं प्रधानमंत्री नरेंद्र मोदी अद्य प्रयागराजं गच्छेत्। सार्ध-5,000,00,000-रूप्यकात्मिकीनाम् अनेकासां विकासपरियोजनानाम् उद्घाटनं शुभारम्भं च कुर्यात् असौ। तमिलनाडुराज्यस्य डिण्डीगुल इति स्थलस्य एकस्मिन् निजी चिकित्सालये दाहस्थितिः। एकं बालं समेत्य 6 रोगिणां मृत्युः, 20 च व्रणिताः। विश्व शत्रुञ्जय प्रतियोगितां विजित्य भारतस्य डी गुकेशेन सृष्टः इतिहासः। जगति सर्वतः कनिष्ठः अथ विश्वनाथन आनंद इत्येतस्मात् पश्चात् भारतेनाप्तः नवः विश्वविजेता। राष्ट्रपति प्रधानमन्त्रिभ्याम् असौ भारत गौरवकरः विशेषतः वर्धापितः। अथ वार्ताः विस्तरेण। संसदि अद्य भारतस्य संविधानमाधृत्य विशेषचर्चा समारब्धा स्यात्। संविधानस्य प्रवर्तनात् 75 वर्षेभ्यः परम् अद्य प्रभृति दिवसद्वयावधिकं चर्चासत्रं लोकसभायां जायेत। यद्यपि अद्य द्विप्रहरे 12 वादनं यावत् प्रश्नकालः भवेत्, ततः संविधानमाधृत्य चर्चा समारब्धा भवेत्। राज्यसभायाम् इतः परं डिसेम्बर मासस्य 16-17 च दिनाङ्कयोः एतत्सम्बद्धा चर्चा जायेत। संसदि आतङ्कवाद्याक्रमणस्य अद्य 23तमवर्षपरः दुस्मृतिदिवसः अस्ति। हुतिङ्गतानां सम्मानने संसद्भवने तावत् अद्य कार्यक्रमः आयोजितः भवेत्। तावत् संसद्गतकार्याणि तावत् अद्य यथा यथं भवेयुः एव। अद्य अनेकानि विधेयकानि अपि सन्ति सूचीबद्धानि, यत्र लोकसभायां गोवाराज्ये विधानसभानिर्वाचनक्षेत्रेषु अनुसूचितजनजातिवर्गीयाणां प्रातिनिध्यसमायोजनपरे विधेयके विशेषचर्चा अद्य भवेत्। प्रधानमंत्री नरेंद्र मोदी अद्य तीर्थनगरीं प्रयागराजं गच्छेत्। अथ आगामि महाकुंभार्थं विभिन्नाः परियोजनाः समुद्घाटयेत्। प्रधानमंत्री संगमस्थले अर्चनादिकं कृत्वा समीपस्थिते अक्षयवटवृक्षस्थले प्रार्थनां कुर्यात्। ततः असौ हनुमन्मन्दिरे अथ सरस्वतीकूपे च दर्शनपूजनादिकं कुर्यात्। प्रधानमंत्री महाकुंभप्रदर्शिनीस्थलमपि निरीक्षेत। प्रयागराजे प्रायः सार्ध-5,000,00,000-रूप्यकात्मिकीनाम् अनेकासां विकासपरियोजनानाम् उद्घाटनं शुभारम्भं च कुर्यात्। एतासु परियोजनासु प्रयागराजे आधारभूतसुविधाः संवर्धितुं, निर्बाधसम्पर्कप्रदानार्थं च नूतनाः मार्गाः, ऊर्ध्वगामिमार्गाः, तीरेषु मार्गादिप्रभृतयः विभिन्नाः रेलपरियोजनाः अथ मार्गपरियोजनाः सम्मिलिताः सन्ति। प्रधानमंत्री तत्रैव कुंभसहायकस्य चैटबॉट इत्येतस्य अपि शुभारम्भं कुर्यात्। प्रधानमंत्री नरेंद्र मोदी संयुक्तारबामीरातस्य उपप्रधानमन्त्रिणम् अथ विदेशमन्त्रिणं शेख अब्दुल्ला बिन जायद अल नाह्यान इत्येतम् अमिलत्। मेलनावधौ उभाभ्यां सहयोगं दृढयितुं बलं प्रदत्तम्। एतस्मिन् अवधौ प्रधानमंत्री पश्चिमैशिया क्षेत्रस्य अथ व्यापकक्षेत्राणां दीर्घकालिकशान्तेः, स्थिरतायै, सुरक्षासमर्थनाय च भारतीयां प्रतिबद्धतां पुनरुपस्थापितवान्। संयुक्तारबामीरातदेशे च बृहत्तरे भारतीयसमुदायस्य कल्याणं सुनिश्चेतुं तन्नेतृत्वं प्रति धन्यवादभावमपि प्रकटितवान् प्रधानमंत्री मोदी। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः नेपालदेशस्य सेनाध्यक्षं जनरल पदासीनम् अशोकराज सिग्देल इत्येतं भारतीयसेनायाः जनरल इति मानदोपाधिना सम्मानितं कृतवती। नेपालदेशस्य सेनाध्यक्षः अशोकराज सिग्देल इत्येषः 4 दिवसीयायां भारतयात्रायामस्ति। एतस्याः यात्रायाः उद्देश्यं द्विपक्षीयसैन्यसहयोगसंवर्धनम् अथ रक्षासहयोगार्थं नूतनसम्भावनानाम् अन्वेषणम् अस्ति। लोकसभाध्यक्षः ओम बिड़ला इत्यसौ वर्धमानाः मार्गदुर्घटनाः अवरोधनार्थं सामाजिकजागरूकतायाः महत्तां प्रतिपादितवान्।
विशेषरूपेण युवानः मार्गदुर्घटनाः आलक्ष्य जागरूकाः भवन्तु इति असौ उक्तवान्। सहैव लोकसभाध्यक्षः उक्तवान् यत् मार्गदुर्घटनाः अल्पाः कर्तुं सामूहिकरूपेण गभीराः प्रयासाः करणीयाः इति। हमको गंभीर प्रयास करना चाहिए कि हम सड़क दुर्घटनाओं को रोकने में कामयाब हो सकें, और इसके लिए जब तक हम समाज में जागृति नहीं करेंगे, विशेष रूप से नौजवानों को इस गंभीर दुर्घटनाओं के बारे में नहीं बताएंगे, जब तक हम दुर्घटनाओं को कमी नहीं कर पाएंगे। इसलिए समाज को जागृत करना, दिशा देना, ये भी हम सब जनप्रतिनिधियों का दायित्व है। CII इति संस्थानेन आयोजिते एकस्मिन् कार्यक्रमे केन्द्रीय वित्तमन्त्रिपदासीना निर्मला सीतारामन् वर्या अवदत् यत् वैश्विकस्तरे मुद्रास्फीतिः प्रमुखा समाह्वानरूपा अस्ति। अथ एतस्याः सर्वतः बृहत् कारणं विश्वस्मिन् प्रवर्तमाना युद्धस्थितिः अस्ति। अस्माभिः न योद्धव्यम्। वित्तमन्त्री अवदत् वैश्विकस्तरे उद्योगक्षेत्रं प्रशासनं च परस्परं मिलित्वा कार्यं कुर्याताम्। एतद्धि शान्तिस्थापनायै परमावश्यकम् अस्ति। Inflation globally is a big challenge, but inflation, as you know, doesn't respect borders. Inflation is so contagious that nowhere is any country's effort today is completely successful, because beyond its powers are inflation forces which come in. And therefore, the primary cause, I would think, is the disruption, the skirmish, the war, and as a result, world is facing a challenge which is reflected in very many ways in our economies. देशस्य मुख्यः आर्थिकपरामर्शदाता वी अनन्तनागेश्वरन् इत्यसौ नवदिल्ल्याम् ऐषमः वैश्विकार्थिकनीतिमञ्चस्य कार्यक्रमं सम्बोधितवान्। सम्बोधनक्रमे असौ देशस्य अर्थव्यवस्थां सुदृढयितुं विषयम् उपस्थापितवान्। अथ तत्समक्षं विद्यमानानि समाह्वानानि अपि सविस्तरं चर्चितवान्। नागेश्वरन् वर्यः उक्तवान् यत् कोविड महामार्याः अनन्तरं प्रशासनस्य नीतिभिः देशस्य सकलगृहोत्पादापेक्षया धनप्रवाहे वृद्धिः समङ्किता अस्ति। We are happy about the fact is that on the right side what you see is that capital formation as a share of GDP was 27.3% pre-COVID, and because of balance sheet issues in the private sector, and now it has increased to 30.8%, a 3.5 percentage point increase, largely because of government-driven public investment. But I must add that the private sector is also beginning to deploy its capital with the much better balance sheets, much better profitability, and that we think will continue. So in that sense, we do see this number heading towards the mid-30s in the course of the next 5 years. तमिलनाडु राज्यस्य डिण्डिगुल इति स्थलस्य एकस्मिन् नैजचिकित्सालये दाहस्थितिः जाता। तत्र च एकं बालं समेत्य 6 रोगिणां मृत्युः अभवत्, 20 च तत्र व्रणिताः जाताः इति यथासमयं सूच्यमानमस्ति। दाहस्थितिः एषा विद्युत्प्रवाहे दोषकारणात् अकस्मात् उद्भूता। जनपदाधिकारी तत्रत्यः तावत् चिकित्सालयं गत्वा तत्रत्यां स्थितिं निरीक्षितवान्। सिंगापुर देशे आयोज्यमानायाः विश्वशत्रुञ्जय प्रतियोगितायाः 14 क्रमे ह्यः भारतस्य डी गुकेशः अथ चीनदेशस्य डिङ् लिरेन् इत्यसौ च सम्मुखौ जातौ, यत्र भारतस्य डी गुकेशः स्पर्धाम् एतां विजितवान्। 14 क्रमसमन्वितायां विश्वशत्रुञ्जय प्रतियोगितायां 14 क्रमपरा निर्णायिका हि स्पर्धा तत्र सिंगापुरदेशे तेन सप्रभुत्वं जिता। ऐतिहासिक जयावाप्त्या 18 वर्षदेशीयः गुकेशः अभिनवः विश्वविजेता जातः। गैरी कास्पारोव इत्येतः अपि अल्पीयसि वयसि विश्वविजेतृत्वावाप्त्या डी गुकेश इत्येतेन नवा कीर्तिः आसादिता। एवं भारतपक्षतः विश्वनाथन आनंद इत्येतस्मात् परं डी गुकेशः विश्वविजेता जातः इत्यपि विशेष तथ्यम्। विश्वशत्रुञ्जय प्रतियोगितायाः विजेतारम् 18 वर्षवयोमितं डी गुकेशं राष्ट्रपतिवर्या वर्धापितवती। राष्ट्रपतिवर्यया एक्स इत्यत्र लिखितं
विश्व शत्रुंजय प्रतियोगितायाः विजेतृत्वार्जकाय सर्वतः कनिष्ठाय गुकेशाय हार्दिकानि वर्धापनानि। तेन भारतं बहु गौरवान्वितम् अस्ति। तदीयः जयः एषः शत्रुंजयक्रीडायाः महाशक्तित्वेन भारतस्य प्रभुत्वं दर्शयति। गुकेशेन नूनम् उत्कृष्टं कार्यं विहितमस्ति। प्रत्येकभारतीयपक्षतः कामये यत् भवान् भविष्ये अपि एवमेव सफलः भवतु इति। प्रधानमंत्री नरेंद्र मोदी अपि विश्व शत्रुंजय प्रतियोगितायाः विजेतारं डी गुकेशं वर्धापितवान्। प्रधानमंत्री नरेंद्र मोदी एक्स इत्यत्र गुकेशस्य चित्रं संविभाज्य लिखितवान्। ऐतिहासिकम् अनुकरणीयं च। गुकेशाय तदीयोत्कृष्टोपलब्ध्यर्थं वर्धापनानि। एतच्च तस्य अद्वितीयप्रतिभायाः कठोरश्रमस्य दृढनिश्चयस्य च समेकितः परिणामः अस्ति। तदीयः जयः न केवलं शत्रुंजयक्रीडायाः इतिहासे तदीयं नाम अंकितवान्, अपितु लक्षशः युवमस्तिष्केभ्यः बृहत् स्वप्नदर्शनार्थम् उत्कृष्टतार्जनार्थं च प्रेरितवान् इति। भविष्यगत तदीयप्रयासार्थं मदीयाः शुभकामनाः। एतत् हि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।